ध्यात्वा सरस्वतीं देवीं गणनाथं विनायकं राजा दशरथस्तोत्रं सौरेरिदमथाब्रवीत्। दशरथ उवाच नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्णे वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधो दृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वै राज्यं हृष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरो रगाः त्वया विलोकिताः सर्वे नाशय्यान्ति समूलतः। प्रसादं कुरु मे देव वरार्होऽहमुपागतः एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। अब्रवीच्च पुनर्वाक्यं हृष्टरोमा तु भास्करिः तुष्टोऽहं राजेन्द्रस्तवेनानेन सुव्रत। वरं ब्रूहि प्रदास्यामि स्वेच्छया रघुनन्दन। दशरथ उवाच अद्य प्रभृति ते सौरे पीडा कार्या न कस्यचित् देवासुरमनुष्याणां पशुपक्षिसरीसृपां। शनिरुवाच गृह्णन्तीति ग्रहाः सर्वे ग्रहाः पीडाकराः स्मृताः अदेयं याञ्चितं राजन् किञ्चिद् युक्तं वदाम्यहम्। त्वया प्रोक्तमिदं स्तोत्रं यः पठिष्यति मानवः एककालं द्विकालं वा पीडामुक्तो भवेत् क्षणात्। देवासुरमनुष्याणां सिद्धविद्याधृरक्षसां मृत्युं मृत्युगतो दद्यां जन्मन्यन्ते चतुर्थके। यः पुनः श्रद्धया युक्तः शुचिर्भूत्वा समाहितः शमीपत्रैः समभ्यर्च प्रतिमां लोहजां मम। माशौदनतिलैर्मिश्रं दध्यान् च दक्षिणां कृष्णाङ्गां वृषभं वापि यो वै दद्याद्विजातये। मद्दिने तु विशेषेण स्तोत्रेणानेन पूजयेत् पूजयित्वा जपेत् स्तोत्रं भूत्वा चैव कृताञ्जलि। तस्य पीडा न चैवाहं करिष्यामि कदाचन गोचरे जन्मलग्ने वा दशास्वन्तर्दशासु च। रक्षामि सततं तस्य पीडाञ्चापि ग्रहस्य च अनेनैन विधानेन पीडामुक्तं जगद् भवेत्। ॐ शं शनैश्चराय नमः।